मेरुवाचे विलागतम् वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रजितिश्च मे तीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे व्याणश्च मे शुश्च मे चित्तम् च महातीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च मे गोजश्च मे सहश्च महायुश्च मे जरा च महात्मा च मे धनुश्च मे शर्म च मे मर्म च मेऽङ्गानि च मे स्थानि च मे मनोगम् निज मे शरीराणि च मे दैर्घ्यम् च महाधिपत्यम् च मे मन्यश्च मे भावश्च मे वश्च मेऽम्भश्च मे सेवा च मे महिमा च मे परिमा च मे प्रतिमा च मे भस्मा च मे द्राभुजा च मे वृत्तम् च मे वृत्तिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वसश्च मे स्पृशिश्च मे क्रीडा च मे रोजश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यम् च मे सुखम् च मे सुपथम् च मरुद्रम् च मरुद्धिश्च मे कृत्तम् च मे कृत्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मगश्च मे मृगम् च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे मत्स्यश्च मे गजश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे दन्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सोश्च मे प्रसोश्च मे शीरम् च मे नयश्च मे घृतम् च मे मृतम् च मे यक्ष्मम् च मे नामयच्च मे जीवानम् च मे दीर्घायुत्वम् च मे अनमित्रम् च मे भयम् च मे सुखम् च मे सगणम् च मे शोषा च मे सुदिनम् च मे च मे सोढुता च मे भयश्च मे रसश्च मे घृतम् च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृतिश्च मे वृष्टिश्च मे जैत्रम् च महोद्भिद्यम् च मे रगश्च मे रागश्च मे पुष्टम् च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोगश्च मे पूर्णम् च मे पूर्णधरम् च मे क्षिदिश्च मे कूयमाश्च मे अन्नम् च मे क्षुच्च मे प्रियगश्च मे यवाश्च मे भाषाश्च मे शिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गमश्च मे नमश्च मे श्यामाकाश्च मे नीलाश्च मे अश्वा च मे मृत्तिका च मे गरगश्च मे पर्वताश्च मे शिखदाश्च मे वनस्पतयश्च मे हिरण्यम् च मे गश्च मे शीशम् च मे त्रवश्च मे श्यामम् च मे लोहम् च मे अग्निश्च महावश्च मे वीरुधश्च महोढसयश्च मे गृह्णपञ्चम् च मे गृह्णपञ्चम् च मे ग्राम्याश्च मे प्रसवारण्याश्च गज्ञेन कल्पन्ता वित्तम् च मे वित्तश्च मे भोजम् च मे भोजश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च मगेवश्च मगितिश्च मे गतिश्च मे अग्निश्च मगिन्द्रश्च मे सोमश्च मगिन्द्रश्च मे सविता च मगिन्द्रश्च मे सरस्वती च मगिन्द्रश्च मे पूषा च मगिन्द्रश्च मे बृहस्पतिश्च मगिन्द्रश्च मे मित्रश्च मगिन्द्रश्च मे वरुणश्च मगिन्द्रश्च मे स्रष्टा च मगिन्द्रश्च मे दाता च मगिन्द्रश्च मे विष्णश्च मगिन्द्रश्च मे तिरो च मगिन्द्रश्च मे मरुतश्च मगिन्द्रश्च मे विश्वे च मे देवागिन्द्रश्च मे पृथिवी च मगिन्द्रश्च मे अन्तरिक्षम् च मगिन्द्रश्च मे द्यौश्च मगिन्द्रश्च मे दिशश्च मगिन्द्रश्च मे मूर्धा च मगिन्द्रश्च मे प्रजापतिश्च मगिन्द्रश्च मे